ॐ श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 28 पाठः गतपाठः प्रवृत्तः। 28 अस्मिन् पाठे आदौ तावत् भुवो अवकल्कने इति धातोः रूपाणि वयम् उक्तवन्तः। आरम्भस्तु अस्य धातोः विगतपाठे एव जातः। ततः कृपेश्च नाम अवकल्कनार्थे अस्यापि अयमपि धातुः णिचन् लभते इति पठितं। तदनन्तरं गणसूत्रं पठितम् आस्वदः सकर्मकात् नाम इतः अग्रे स्वदधातोः पूर्वं ये धातवः सन्ति तेभ्यः धातुभ्यः सकर्मकेभ्यः एव णिच् इत्युक्तम्। ततश्च भाषार्थाः 31 धातवः अग्रे ये अस्माभिः पठिताः तेषु ग्रसग्रहणे पुषधारणे दलविदारणे पटपुटलुटल् तुजिपिजि नैव भाषार्थाः तु पट इत्यतः आरब्धाः। ततः पूर्वं ग्रसग्रहणे पुषधारणे दलविदारणे एते धातवः पठिताः। तदनन्तरं भाषार्थाः 31 पठिताः। तेष्वपि पटपुटलुट तुजिमिजि एतेषां धातूनां रूपाणि अस्माभिः उक्तानि सन्ति। गतपाठे पाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। पटपुटेति 31 धातवः आद्यास्त्रयष्टान्ताः आद्यद्वितीयौ पवर्गप्रथमादि चतुर्थाद्या 11 इदितः त्रिसिपिसि इदुपधौ अदुपधौ इत्येके 16 इदितौ इति अयञ्च भागः अस्माभिः व्याख्यागतः गते पाठे पठितः। अयम् अस्मत्क्रमे 28 पाठः प्रवृत्तः अभूत्। अधुना तावत् चुरादिप्रकरणस्यास्य 29 पाठः अस्माकं क्रमे तत्र आरब्धो भवति। अत्र अग्रिमः धातुः भाषार्थकेषु अस्ति पिजि इति। णिचि अपि च नुमि पिञ्जि इति धातुः अत्र अयं सिद्धो भवति। अतः लटि परस्मैपदपक्षे पिञ्जयति पिञ्जयतः पिञ्जयन्ति पिञ्जयसि पिञ्जयथः पिञ्जयथ पिञ्जयामि पिञ्जयावः पिञ्जयामः लिटि पिञ्जयाञ्चकार पिञ्जयाञ्चक्रतुः पिञ्जयाञ्चक्रुः पिञ्जयाञ्चकर्थ पिञ्जयाञ्चकृतुः पिञ्जयाञ्चक्र पिञ्जयाञ्चकार पिञ्जयाञ्चकर पिञ्जयाञ्चकृव पिञ्जयाञ्चकृम भुवि लिटि पिञ्जयां बभूव पिञ्जयां बभूवतुः पिञ्जयां बभूवुः पिञ्जयां बभूविथ पिञ्जयां बभूवथुः पिञ्जयां बभूव पिञ्जयां बभूव पिञ्जयां बभूविव पिञ्जयां बभूविम। ततः असिलिटि पिञ्जयामास पिञ्जयामासतुः पिञ्जयामासुः पिञ्जयामासिथ पिञ्जयामासतुः पिञ्जयामास पिञ्जयामास पिञ्जयामासिव पिञ्जयामासिम। आत्मनेपदपक्षे पिञ्जयाञ्चकार पिञ्जयाञ्चक्रे पिञ्जयाञ्चक्राते पिञ्जयाञ्चक्रिरे
पिञ्जयाञ्चकृषे पिञ्जयाञ्चक्राथे पिञ्जयाञ्चकृध्वे पिञ्जयाञ्चक्रे पिञ्जयाञ्चकृमहे पिञ्जयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पिञ्जयिता पिञ्जयितारौ पिञ्जयितारः पिञ्जयितासि पिञ्जयितास्थः पिञ्जयितास्था पिञ्जयितास्मि पिञ्जयितास्वः पिञ्जयितास्मः। आत्मनेपदपक्षे पिञ्जयिता पिञ्जयितारौ पिञ्जयितारः पिञ्जयितासे पिञ्जयितासाथे पिञ्जयिताद्भे पिञ्जयिताहे पिञ्जयितास्वहे पिञ्जयितास्महे। लृटि परस्मैपदपक्षे पिञ्जयिष्यति पिञ्जयिष्यतः पिञ्जयिष्यन्ति पिञ्जयिष्यसि पिञ्जयिष्यथः पिञ्जयिष्यथः पिञ्जयिष्यामि पिञ्जयिष्यावः पिञ्जयिष्यामः। आत्मनेपदपक्षे पिञ्जयिष्यते पिञ्जयिष्येते पिञ्जयिष्यन्ते पिञ्जयिष्यसे पिञ्जयिष्येथे पिञ्जयिष्यध्वे पिञ्जयिष्ये पिञ्जयिष्यावहे पिञ्जयिष्यामहे। ततः लोटि परस्मैपदपक्षे पिञ्जयतु पिञ्जयतात् पिञ्जयतां पिञ्जयन्तु पिञ्जय पिञ्जयतात् पिञ्जयतं पिञ्जयत पिञ्जयानि पिञ्जयाव पिञ्जयाम। आत्मनेपदपक्षे पिञ्जयतां पिञ्जयेतां पिञ्जयन्तां पिञ्जयस्व पिञ्जयेथां पिञ्जयध्वं पिञ्जयै पिञ्जयावहै पिञ्जयामहै। लुङि परस्मैपदपक्षे अपिञ्जयत् अपिञ्जयताम् अपिञ्जयन् क्षन्तव्यः लङि परस्मैपदपक्षे अपिञ्जयत् अपिञ्जयताम् अपिञ्जयन् अपिञ्जयः अपिञ्जयतम् अपिञ्जयत अपिञ्जयम् अपिञ्जयाव अपिञ्जयाम। आत्मनेपदपक्षे अपिञ्जयता अपिञ्जयेताम् अपिञ्जयन्ता अपिञ्जयथाः अपिञ्जयेथाम् अपिञ्जयध्वम् अपिञ्जये अपिञ्जयावहि अपिञ्जयामहि। विधिलिङि परस्मैपदपक्षे पिञ्जयेत् पिञ्जयेतां पिञ्जयेयुः पिञ्जयेः पिञ्जयेतं पिञ्जयेत पिञ्जयेयं पिञ्जयेव पिञ्जयेम। आत्मनेपदपक्षे पिञ्जयेत पिञ्जयेयातां पिञ्जयेरन् पिञ्जयेथाः पिञ्जयेयाथां पिञ्जयेध्वं पिञ्जयेय पिञ्जयेवहि पिञ्जयेमहि। आशीलिङि परस्मैपदपक्षे पिञ्जात् पिञ्जास्तां पिञ्जासुः पिञ्जाः पिञ्जास्तं पिञ्जास्त पिञ्जासं पिञ्जास्व पिञ्जास्म। आत्मनेपदपक्षे पिञ्जयीषीष्ट पिञ्जयीषीयास्तां पिञ्जयीषीरन् पिञ्जयीषीष्ठाः पिञ्जयीषीयास्थां पिञ्जयीषीढ्वं पिञ्जयीषीय पिञ्जयीषीवहि पिञ्जयीषीमहि। लुङि परस्मैपदपक्षे अपिपिञ्जत् अपिपिञ्जताम् अपिपिञ्जन् अपिपिञ्जः अपिपिञ्जतम् अपिपिञ्जत अपिपिञ्जम् अपिपिञ्जाव अपिपिञ्जाम। आत्मनेपदपक्षे अपिपिञ्जत अपिपिञ्जेताम् अपिपिञ्जन्त अपिपिञ्जथाः अपिपिञ्जेथाम् अपिपिञ्जध्वम् अपिपिञ्जे अपिपिञ्जावहि अपिपिञ्जामहि। लृङि परस्मैपदपक्षे अपिञ्जयिष्यत् अपिञ्जयिष्यताम् अपिञ्जयिष्यन् अपिञ्जयिष्यः अपिञ्जयिष्यतम् अपिञ्जयिष्यत अपिञ्जयिष्यम् अपिञ्जयिष्याव अपिञ्जयिष्याम। आत्मनेपदपक्षे लृङि अपिञ्जयिष्यत अपिञ्जयिष्येताम् अपिञ्जयिष्यन्त अपिञ्जयिष्यथाः अपिञ्जयिष्येथाम् अपिञ्जयिष्यध्वम् अपिञ्जयिष्ये अपिञ्जयिष्यावहि अपिञ्जयिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। इदित् अयं धातुः अतः णिजभावपक्षे अपि रूपाणि भवन्ति। इदित् करणस्य णिजः पाक्षिकत्वे लिङ्गत्वात्। अतः लटि पिञ्जति पिञ्जतः पिञ्जन्ति पिञ्जसि पिञ्जतः पिञ्जतः पिञ्जामि पिञ्जावः पिञ्जामः। लिटि पिपिञ्ज पिपिञ्जतुः पिपिञ्जुः पिपिञ्जितः पिपिञ्जथुः पिपिञ्ज पिपिञ्ज पिपिञ्जिव पिपिञ्जिम। ततः लुटि पिञ्जिता पिञ्जितारौ पिञ्जितारः पिञ्जितासि पिञ्जितास्थः पिञ्जितास्था पिञ्जितास्मि पिञ्जितास्वः पिञ्जितास्मः। तदनन्तरं लुटि सम्पन्नानि खलु लृटि पिञ्जिष्यति पिञ्जिष्यतः पिञ्जिष्यन्ति पिञ्जिष्यसि पिञ्जिष्यथः पिञ्जिष्यथः पिञ्जिष्यामि पिञ्जिष्यावः पिञ्जिष्यामः। लोटि पिञ्जतु पिञ्जतात् पिञ्जतां पिञ्जन्तु पिञ्जतात् पिञ्जतं पिञ्जत पिञ्जानि पिञ्जाव पिञ्जाम। लङि अपिञ्जत् अपिञ्जताम् अपिञ्जन् अपिञ्जः अपिञ्जतम् अपिञ्जत अपिञ्जम् अपिञ्जाव अपिञ्जाम। ततः
विधिलिंगी पिञ्जेत पिञ्जेतां पिञ्जेयुः पिञ्जेः पिञ्जेतं पिञ्जेत पिञ्जेयं पिञ्जेव पिञ्जेम। तदनन्तरम् आशीर्लिङ्गि पिञ्जात् पिञ्जास्तां पिञ्जासुः पिञ्जाः पिञ्जास्तं पिञ्जास्त पिञ्जासं पिञ्जास्व पिञ्जास्म लुङि अपिञ्जीत् अपिञ्जिष्टाम् अपिञ्जिषुः अपिञ्जीः अपिञ्जिष्टम् अपिञ्जिष्टा अपिञ्जिषम् अपिञ्जिष्व अपिञ्जिष्म। ततः लृङि अपिञ्जिष्यत् अपिञ्जिष्यताम् अपिञ्जिष्यन् अपिञ्जिष्यः अपिञ्जिष्यतम् अपिञ्जिष्यत अपिञ्जिष्यन् अपिञ्जिष्याव अपिञ्जिष्याम। अग्रे धातुः अस्ति लुचि। अयमपि भाषार्थकः एव। इदित्वात् नुम् ण्यन्तः लुञ्जि इति धातुः भवति। अतः लटि परस्मैपदपक्षे लुञ्जयति लुञ्जयतः लुञ्जयन्ति लुञ्जयसि लुञ्जयथः लुञ्जयथ लुञ्जयामि लुञ्जयावः लुञ्जयामः। आत्मनेपदपक्षे लुञ्जयते लुञ्जयेते लुञ्जयन्ते लुञ्जयसे लुञ्जयेथे लुञ्जयध्वे लुञ्जये लुञ्जयावहे लुञ्जयामहे। लिटि परस्मैपदपक्षे लुञ्जयाञ्चकार लुञ्जयाञ्चक्रुतुः लुञ्जयाञ्चक्रुः लुञ्जयाञ्चकर्थ लुञ्जयाञ्चक्रुतुः लुञ्जयाञ्चक्र लुञ्जयाञ्चकार लुञ्जयाञ्चकर लुञ्जयाञ्चकृव लुञ्जयाञ्चकृम। भुविलिटि लुञ्जयां बभूव लुञ्जयां बभूवतुः लुञ्जयां बभूवुः लुञ्जयां बभूविथ लुञ्जयां बभूवथुः लुञ्जयां बभूव लुञ्जयां बभूव लुञ्जयां बभूविव लुञ्जयां बभूविम। असिलिटि लुञ्जयामास लुञ्जयामासतुः लुञ्जयामासुः लुञ्जयामासिथ लुञ्जयामासथुः लुञ्जयामास लुञ्जयामास लुञ्जयामासिव लुञ्जयामासिम। आत्मनेपदपक्षे लुञ्जयाञ्चक्रे लुञ्जयाञ्चक्राते लुञ्जयाञ्चक्रिरे लुञ्जयाञ्चकृषे लुञ्जयाञ्चक्राते लुञ्जयाञ्चकृढ्वे लुञ्जयाञ्चक्रे लुञ्जयाञ्चकृवहे लुञ्जयाञ्चकृमहे। ततः लोटि परस्मैपदपक्षे लुटि परस्मैपदपक्षे लुञ्जयिता लुञ्जयितारो लुञ्जयितारः लुञ्जयितासे लुञ्जयितासाथे लुञ्जयिताद्वे लुञ्जयिताहे लुञ्जयितास्वहे लुञ्जयितास्महे। आत्मनेपदपक्षे लुञ्जयिता लुञ्जयितारो लुञ्जयितारः लुञ्जयितासे लुञ्जयितासाथे लुञ्जयिताद्वे लुञ्जयिताहे लुञ्जयितास्वहे लुञ्जयितास्महे। लृटि परस्मैपदपक्षे लुञ्जयिष्यति लुञ्जयिष्यतः लुञ्जयिष्यन्ति लुञ्जयिष्यसि लुञ्जयिष्यथः लुञ्जयिष्यथ लुञ्जयिष्यामि लुञ्जयिष्यावः लुञ्जयिष्यामः। आत्मनेपदपक्षे लुञ्जयिष्यते लुञ्जयिष्येते लुञ्जयिष्यन्ते लुञ्जयिष्यसे लुञ्जयिष्येथे लुञ्जयिष्यध्वे लुञ्जयिष्ये लुञ्जयिष्यावहि लुञ्जयिष्यावहे लुञ्जयिष्यामहे। लोटि परस्मैपदपक्षे लुञ्जयतु लुञ्जयतात् लुञ्जयतां लुञ्जयन्तु लुञ्जय लुञ्जयतात् लुञ्जयतं लुञ्जयत लुञ्जयानि लुञ्जयाव लुञ्जयाम। आत्मनेपदपक्षे लुञ्जयतां लुञ्जयेतां लुञ्जयन्तां लुञ्जयस्व लुञ्जयेथां लुञ्जयध्वं लुञ्जयै लुञ्जयावहै लुञ्जयामहै। लङि परस्मैपदपक्षे अलुञ्जयत् अलुञ्जयताम् अलुञ्जयन् अलुञ्जयः अलुञ्जयतम् अलुञ्जयत अलुञ्जयम् अलुञ्जयाव अलुञ्जयाम। आत्मनेपदपक्षे अलुञ्जयत अलुञ्जयत अलुञ्जयेताम् अलुञ्जयन्त अलुञ्जयथाः अलुञ्जयेथाम् अलुञ्जयध्वम् अलुञ्जये अलुञ्जयावहि अलुञ्जयामहि। विधिलिङ्गि परस्मैपदपक्षे लुञ्जयेत् लुञ्जयेतां लुञ्जयेयुः लुञ्जयेः लुञ्जयेतं लुञ्जयेत लुञ्जयेयं लुञ्जयेव लुञ्जयेम। आत्मनेपदपक्षे लुञ्जयेथ लुञ्जयेयातां लुञ्जयेरन् लुञ्जयेथाः लुञ्जयेयाथां लुञ्जयेध्वं लुञ्जयेय लुञ्जयेवहि लुञ्जयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे लुञ्जात् लुञ्जास्तां लुञ्जासुः लुञ्जाः लुञ्जास्तं लुञ्जास्त लुञ्जासं लुञ्जास्व लुञ्जास्म। आत्मनेपदपक्षे लुञ्जयिषीष्ट लुञ्जयिषीयास्तां लुञ्जयिषीरन् लुञ्जयिषीष्ठाः लुञ्जयिषीयास्थां लुञ्जयिषीढ्वं लुञ्जयिषीय लुञ्जयिषीवहि
अलुलुञ्जत् अलुलुञ्जताम् अलुलुञ्जन् अलुलुञ्जः अलुलुञ्जतम् अलुलुञ्जता अलुलुञ्जम् अलुलुञ्जाव अलुलुञ्जाम आत्मनेपदपक्षे अलुलुञ्जत अलुलुञ्जेताम् अलुलुञ्जन्त अलुलुञ्जथाः अलुलुञ्जेथाम् अलुलुञ्जध्वम् अलुलुञ्जे अलुलुञ्जावहि अलुलुञ्जामहि लृङि परस्मैपदपक्षे अलुञ्जयिष्यत् अलुञ्जयिष्यताम् अलुञ्जयिष्यन् अलुञ्जयिष्यः अलुञ्जयिष्यतम् अलुञ्जयिष्यत अलुञ्जयिष्यम् अलुञ्जयिष्याव अलुञ्जयिष्याम आत्मनेपदपक्षे अलुञ्जयिष्यत अलुञ्जयिष्येताम् अलुञ्जयिष्यन्त अलुञ्जयिष्यथाः अलुञ्जयिष्येथाम् अलुञ्जयिष्यध्वम् अलुञ्जयिष्ये अलुञ्जयिष्यावहि अलुञ्जयिष्यामहि ततः अग्रे नाम अस्य णिजभावपक्षे अपि रूपाणि वक्तव्यानि सन्ति। तत्र लटि लुञ्जति लुञ्जतः लुञ्जन्ति लुञ्जसि लुञ्जथः लुञ्जथः लुञ्जामि लुञ्जावः लुञ्जामः लिटि लुलुञ्ज लुलुञ्जतुः लुलुञ्जुः लुलुञ्जिथ लुलुञ्जथुः लुलुञ्ज लुलुञ्ज लुलुञ्जिव लुलुञ्जिम लुटि लुञ्जिता लुञ्जितारौ लुञ्जितारः लुञ्जितासि लुञ्जितास्तः लुञ्जितास्थः लुञ्जितास्मि लुञ्जितास्वः लुञ्जितास्मः लृटि लुञ्जिष्यति लुञ्जिष्यतः लुञ्जिष्यन्ति लुञ्जिष्यसि लुञ्जिष्यथः लुञ्जिष्यथः लुञ्जिष्यामि लुञ्जिष्यावः लुञ्जिष्यामः लोटि लुञ्जता लुञ्जतु लुञ्जतात लुञ्जतां लुञ्जन्तु लुञ्ज लुञ्जतात लुञ्जतं लुञ्जत लुञ्जानि लुञ्जाव लुञ्जाम लङि अलुञ्जत् अलुञ्जताम् अलुञ्जन् अलुञ्जः अलुञ्जतम् अलुञ्जत अलुञ्जम् अलुञ्जाव अलुञ्जाम विधिलिङि लुञ्जेत लुञ्जेतां लुञ्जेयुः लुञ्जेः लुञ्जेतं लुञ्जेत लुञ्जेः लुञ्जेयं लुञ्जेव लुञ्जेम आश्रिलिङि लुञ्जात् लुञ्जास्तां लुञ्जासुः लुञ्जाः लुञ्जास्तं लुञ्जास्त लुञ्जासं लुञ्जास्व लुञ्जास्म लुङि अलुञ्जीत् अलुञ्जिष्टाम् अलुञ्जिषुः अलुञ्जीः अलुञ्जिष्णम् अलुञ्जिष्ट अलुञ्जिषम् अलुञ्जिष्व अलुञ्जिष्म लृङि अलुञ्जिष्यत् अलुञ्जिष्यताम् अलुञ्जिष्यन् अलुञ्जिष्यः अलुञ्जिष्यतम् अलुञ्जिष्यत अलुञ्जिष्यम् अलुञ्जिष्याव अलुञ्जिष्याम अग्रे धातुः अस्ति भजि भाषार्थकेषु एषः अपि इदित् ण्यन्तः भञ्जि इति भवति णिजपक्षे रूपाणि लटि परस्मैपदपक्षे उच्यन्ते भञ्जयति भञ्जयतः भञ्जयन्ति भञ्जयसि भञ्जयथः भञ्जयथ भञ्जयामि भञ्जयावः भञ्जयामः आत्मनेपदपक्षे भञ्जयते भञ्जयेते भञ्जयन्ते भञ्जयसे भञ्जयेथे भञ्जयद्भे भञ्जये भञ्जयावहे भञ्जयामहे लिटि परस्मैपदपक्षे भञ्जयाञ्चकार भञ्जयाञ्चक्रतुः भञ्जयाञ्चक्रुः भञ्जयाञ्चकर्थ भञ्जयाञ्चक्रतुः भञ्जयाञ्चक्र भञ्जयाञ्चकार भञ्जयाञ्चकर भञ्जयाञ्चकृव भञ्जयाञ्चकृम भुवि लिटि भञ्जयां बभूव भञ्जयां बभूवतुः भञ्जयां बभूवुः भञ्जयां बभूविध भञ्जयां बभूवतुः भञ्जयां बभूव भञ्जयां बभूव भञ्जयां बभूविव भञ्जयां बभूविम ततः असि लिटि भञ्जयामास भञ्जयामासतुः भञ्जयामास मासुः भञ्जयामासिथ भञ्जयामासथुः भञ्जयामास भञ्जयामास भञ्जयामासिव भञ्जयामासिम ततः आत्मनेपदपक्षे भञ्जयाञ्चक्रे भञ्जयाञ्चक्राते भञ्जयाञ्चक्रिरे भञ्जयाञ्चकृषे भञ्जयाञ्चक्राथे भञ्जयाञ्चकृध्वे भञ्जयाञ्चक्रे भञ्जयाञ्चकृवहे भञ्जयाञ्चकृमहे लुटि परस्मैपदपक्षे भञ्जयिता भञ्जयितारौ भञ्जयितारः भञ्जयितासि भञ्जयितास्थः भञ्जयितास्था भञ्जयितास्मि भञ्जयितास्वः भञ्जयितास्मः आत्मनेपदपक्षे भञ्जयिता भञ्जयितारौ भञ्जयितारः भञ्जयितासे भञ्जयितासाथे भञ्जयिताद्वे भञ्जयिताहे भञ्जयितास्वहे भञ्जयितास्महे लृटि परस्मैपदपक्षे भञ्जयिष्यति भञ्जयिष्यतः भञ्जयिष्यन्ति भञ्जयिष्यसि भञ्जयिष्यथः भञ्जयिष्यथ भञ्जयिष्यामि भञ्जयिष्यावः भञ्जयिष्यामः आत्मनेपदपक्षे भञ्जयिष्यते भञ्जयिष्येते भञ्जयिष्यन्ते
भञ्जयिष्यसे भञ्जयिष्येथे भञ्जयिष्यध्वे भञ्जयिष्ये भञ्जयिष्यावहे भञ्जयिष्यामहे। लोटि परस्मैपदपक्षे भञ्जयतु भञ्जयतात् भञ्जयतां भञ्जयन्तु भञ्जय भञ्जयतात् भञ्जयतं भञ्जयत भञ्जयामि भञ्जयाव भञ्जयाम। आत्मनेपदपक्षे भञ्जयतां भञ्जयेतां भञ्जयन्तां भञ्जयस्व भञ्जयेथां भञ्जयध्वं भञ्जयै भञ्जयावहै भञ्जयामहै। लङि परस्मैपदपक्षे अभञ्जयत् अभञ्जयताम् अभञ्जयन् अभञ्जयः अभञ्जयतम् अभञ्जयत अभञ्जयम् अभञ्जयाव अभञ्जयाम। आत्मनेपदपक्षे अभञ्जयत अभञ्जयेताम् अभञ्जयन्त अभञ्जयथाः अभञ्जयेथाम् अभञ्जयन्त अभञ्जयध्वम् अभञ्जये अभञ्जयावहि अभञ्जयामहि। विधिलिङि परस्मैपदपक्षे भञ्जयेत् भञ्जयेतां भञ्जयेयुः भञ्जयेः भञ्जयेतं भञ्जयेत भञ्जयेयं भञ्जयेव भञ्जयेम। आत्मनेपदपक्षे भञ्जयेत भञ्जयेयातां भञ्जयेरन् भञ्जयेथाः भञ्जयेयाथां भञ्जयेध्वं भञ्जयेय भञ्जयेवहि भञ्जयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे भञ्जात् भञ्जास्तां भञ्जासुः भञ्जाः भञ्जास्तं भञ्जास्ता भञ्जासं भञ्जास्व भञ्जास्म। आत्मनेपदपक्षे भञ्जयीषीष्ठ भञ्जयीषीयास्तां भञ्जयीषीरन् भञ्जयीषीष्ठाः भञ्जयीषीयास्थां भञ्जयीषीध्वं भञ्जयीषीय भञ्जयीषीवहि भञ्जयीषीमहि। लुङि परस्मैपदपक्षे अबभञ्जत् अबभञ्जताम् अबभञ्जन् अबभञ्जः अबभञ्जतम् अबभञ्जत अबभञ्जम् अबभञ्जाव अबभञ्जाम। आत्मनेपदपक्षे अबभञ्जत अबभञ्जेताम् अबभञ्जन्त अबभञ्जथाः अबभञ्जेथाम् अबभञ्जध्वम् अबभञ्जे अबभञ्जावहि अबभञ्जामहि। लृङि परस्मैपदपक्षे अभञ्जयिष्यत् अभञ्जयिष्यताम् अभञ्जयिष्यन् अभञ्जयिष्यः अभञ्जयिष्यतम् अभञ्जयिष्यत अभञ्जयिष्यम् अभञ्जयिष्याव अभञ्जयिष्याम। आत्मनेपदपक्षे अभञ्जयिष्यत अभञ्जयिष्येताम् अभञ्जयिष्यन्त अभञ्जयिष्यथाः अभञ्जयिष्येथाम् अभञ्जयिष्यध्वम् अभञ्जयिष्ये अभञ्जयिष्यावहि अभञ्जयिष्यामहि। णिजभावपक्षे लटि भञ्जति भञ्जतः भञ्जन्ति भञ्जसि भञ्जत्थः भञ्जथः भञ्जामि भञ्जावः भञ्जामः। लिटि बभञ्ज बभञ्जतुः बभञ्जुः बभञ्जिथ बभञ्जथुः बभञ्ज बभञ्ज बभञ्जिव बभञ्जिम। लुटि भञ्जिता भञ्जितारो भञ्जितारः भञ्जितासि भञ्जितास्थः भञ्जितास्थ भञ्जितास्मि भञ्जितास्वः भञ्जितास्मः। लृटि भञ्जिष्यति भञ्जिष्यतः भञ्जिष्यन्ति भञ्जिष्यसि भञ्जिष्यथः भञ्जिष्यथ भञ्जिष्यामि भञ्जिष्यावः भञ्जिष्यामः। लोटि भञ्जतु भञ्जतात् भञ्जतां भञ्जन्तु भञ्ज भञ्जतात् भञ्जतं भञ्जत भञ्जानि भञ्जाव भञ्जाम। लङि अभञ्जत् अभञ्जताम् अभञ्जन् अभञ्जः अभञ्जतम् अभञ्जत अभञ्जम् अभञ्जाव अभञ्जाम। विधिलिङि भञ्जेत् भञ्जेतां भञ्जेयुः भञ्जेः भञ्जेतं भञ्जेत भञ्जेयं भञ्जेव भञ्जेम। आशीर्लिङि भञ्ज्यात् भञ्ज्यास्तां भञ्ज्यासुः भञ्ज्याः भञ्ज्यास्तं भञ्ज्यास्त भञ्ज्यासं भञ्ज्यास्व भञ्ज्यास्म। लृङि अभञ्जिष्यत् अभञ्जिष्यताम् अभञ्जिष्यन् अभञ्जिष्यः अभञ्जिष्यतम् अभञ्जिष्यत अभञ्जिष्यम् अभञ्जिष्यावः अभञ्जिष्याम इति भजि इति धातोः रूपाणि भवन्ति। अग्रे लघि इति अस्ति भाषार्थकः। अस्य रूपाणि वदामः। तत्र णिचि नुमि लङ्घि इति धातुः भवति। णिच् पक्षे लटि परस्मैपदपक्षे तत्र लङ्घयति लङ्घयतः लङ्घयन्ति लङ्घयसि लङ्घयथः लङ्घयथ लङ्घयामि लङ्घयावः लङ्घयामः। आत्मनेपदपक्षे लङ्घयते लङ्घयेते लङ्घयन्ते लङ्घयसे लङ्घयेथे लङ्घयध्वे लङ्घये लङ्घयावहे लङ्घयामहे। लिटि परस्मैपदपक्षे लङ्घयाञ्चकार लङ्घयाञ्चक्रतुः लङ्घयाञ्चक्रुः
लङ्घयान् चकर्थ लङ्घयान् चक्रतुः लङ्घयान् चक्र लङ्घयान् चकार लङ्घयान् चकर लङ्घयान् चक्रुः लङ्घयान् चक्रम भुविलिटि लङ्घयां बभूव लङ्घयां बभूवतुः लङ्घयां बभूवुः लङ्घयां बभूविथ लङ्घयां बभूवतुः लङ्घयां बभूव लङ्घयां बभूव लङ्घयां बभूविव लङ्घयां बभूविम असिलिटि लङ्घयामास लङ्घयामासतुः लङ्घयामासुः लङ्घयामासिथ लङ्घयामासतुः लङ्घयामास लङ्घयामास लङ्घयामासिव लङ्घयामासिम ततः आत्मनेपदपक्षे लङ्घयां चक्रे लङ्घयां चक्राते लङ्घयां चक्रिरे लङ्घयां चकृषे लङ्घयां चक्राथे लङ्घयां चकृड्वे लङ्घयां चक्रे लङ्घयां चक्रुभे लङ्घयां चक्रमहे आत्मनेपदपक्षे नैव इदानीम् अग्रिमलकारः लुटि परस्मैपदपक्षे लङ्घयिता लङ्घयितारौ लङ्घयितारः लङ्घयितासे लङ्घयितासाथे लङ्घयिताद्वे लङ्घयिताहे लङ्घयितास्वहे लङ्घयितास्महे ततः नैव परस्मैपदपक्षे पुनः वदामि सम्यक् नोक्तानि मया लङ्घयिता लङ्घयितारौ लङ्घयितारः लङ्घयितासि लङ्घयितास्थः लङ्घयितास्थ लङ्घयितास्मि लङ्घयितास्वः लङ्घयितास्मः आत्मनेपदपक्षे लङ्घयिता लङ्घयितारौ लङ्घयितारः लङ्घयितासे लङ्घयितासाथे लङ्घयिताद्वे लङ्घयिताहे लङ्घयितास्वहे लङ्घयितास्महे ततः लृटि परस्मैपदपक्षे लङ्घयिष्यति लङ्घयिष्यतः लङ्घयिष्यन्ति लङ्घयिष्यसि लङ्घयिष्यथः लङ्घयिष्यथ लङ्घयिष्यामि लङ्घयिष्यावः लङ्घयिष्यामः आत्मनेपदपक्षे लङ्घयिष्यते लङ्घयिष्येते लङ्घयिष्यन्ते लङ्घयिष्यसे लङ्घयिष्येथे लङ्घयिष्यध्वे लङ्घयिष्ये लङ्घयिष्यावहे लङ्घयिष्यामहे लोटि परस्मैपदपक्षे लङ्घयतु लङ्घयतात् लङ्घयतां लङ्घयन्तु लङ्घय लङ्घयतात् लङ्घयतं लङ्घयत लङ्घयानि लङ्घयाव लङ्घयाम आत्मनेपदपक्षे लङ्घयतां लङ्घयेतां लङ्घयन्तां लङ्घयस्व लङ्घयेथां लङ्घयध्वं लङ्घयै लङ्घयावहै लङ्घयामहै ततः लङि परस्मैपदपक्षे अलङ्घयत् अलङ्घयताम् अलङ्घयन् अलङ्घयः अलङ्घयतम् अलङ्घयत अलङ्घयम् अलङ्घयाव अलङ्घयाम आत्मनेपदपक्षे अलङ्घयत अलङ्घयेताम् अलङ्घयन्त अलङ्घयथाः अलङ्घयेथाम् अलङ्घयध्वम् अलङ्घये अलङ्घयावहि अलङ्घयामहि ततः विधिलिङि परस्मैपदपक्षे लङ्घयेत लङ्घयेतां लङ्घयेयुः लङ्घयेः लङ्घयेतं लङ्घयेत लङ्घयेयं लङ्घयेव लङ्घयेम आत्मनेपदपक्षे लङ्घयेत लङ्घयेयातां लङ्घयेरन् लङ्घयेथाः लङ्घयेयाथां लङ्घयेध्वं लङ्घयेय लङ्घयेवहि लङ्घयेमहि ततः आशीलिङि परस्मैपदपक्षे लङ्घ्यात् लङ्घ्यास्तां लङ्घ्यासुः लङ्घ्याः लङ्घ्यास्तं लङ्घ्यास्त लङ्घ्यासं लङ्घ्यास्व लङ्घ्यास्म आत्मनेपदपक्षे लङ्घयीषीष्ट लङ्घयीषीयास्तां लङ्घयीषीरन् लङ्घयीषीष्ठाः लङ्घयीषीयास्थां लङ्घयीषीढ्वं लङ्घयीषीय लङ्घयीषीवहि लङ्घयीषीमहि लुङि परस्मैपदपक्षे अललङ्घत् अललङ्घताम् अललङ्घन् अललङ्घः अललङ्घतम् अललङ्घत अललङ्घम् अललङ्घाव अललङ्घाम आत्मनेपदपक्षे अललङ्घत अललङ्घेताम् अललङ्घन्त अललङ्घथाः अललङ्घेथाम् अललङ्घध्वम् अललङ्घे अललङ्घावहि अललङ्घामहि लृङि परस्मैपदपक्षे अलङ्घयिष्यत् अलङ्घयिष्यताम् अलङ्घयिष्यन् अलङ्घयिष्यः अलङ्घयिष्यतम् अलङ्घयिष्यत अलङ्घयिष्यम् अलङ्घयिष्याव अलङ्घयिष्याम आत्मनेपदपक्षे अलङ्घयिष्यत अलङ्घयिष्येताम् अलङ्घयिष्यन्त अलङ्घयिष्यथाः अलङ्घयिष्येथाम् अलङ्घयिष्यध्वम् अलङ्घयिष्ये अलङ्घयिष्यावहि अलङ्घयिष्यामहि तदनन्तरम् अग्रे
अस्य णिजभावपक्षे रूपाणि वदामः। लटि लङ्घति लङ्घतः लङ्घन्ति लङ्घसि लङ्घतः लङ्घथ लङ्घामि लङ्घावः लङ्घामः। लिटि ललङ्घ ललङ्घतुः ललङ्घुः ललङ्घिथ ललङ्घथुः ललङ्घ ललङ्घ ललङ्घिव ललङ्घिम। ततः लुटि लङ्घिता लङ्घितारो लङ्घितारः लङ्घितासि लङ्घितास्थः लङ्घितास्थ लङ्घितास्मि लङ्घितास्वः लङ्घितास्मः। लृटि लङ्घिष्यति लङ्घिष्यतः लङ्घिष्यन्ति लङ्घिष्यसि लङ्घिष्यत्थः लङ्घिष्यथ लङ्घिष्यामि लङ्घिष्यावः लङ्घिष्यामः। लङि नैव लोटि लङ्घतु लङ्घतात लङ्घतां लङ्घन्तु लङ्घ लङ्घतात लङ्घतं लङ्घत लङ्घानि लङ्घाव लङ्घाम। लङि अलङ्घत् अलङ्घताम् अलङ्घन् अलङ्घः अलङ्घतम् अलङ्घत अलङ्घम् अलङ्घाव अलङ्घाम। विधिलिङि लङ्घेत लङ्घेतां लङ्घेयुः लङ्घेः लङ्घेतं लङ्घेत लङ्घेयं लङ्घेव लङ्घेम। आशीर्लिङि लङ्घ्यात् लङ्घ्यास्तां लङ्घ्यासुः लङ्घ्याः लङ्घ्यास्तं लङ्घ्यास्ता लङ्घ्यासं लङ्घ्यास्व लङ्घ्यास्म। लुङि अलङ्घीत् अलङ्घिष्टाम् अलङ्घिषुः अलङ्घीः अलङ्घिष्टम् अलङ्घिष्टा अलङ्घिषम् अलङ्घिष्व अलङ्घिष्म। लृङि अलङ्घिष्यत् अलङ्घिष्यताम् अलङ्घिष्यन् अलङ्घिष्यः अलङ्घिष्यतम् अलङ्घिष्यत अलङ्घिष्यम् अलङ्घिष्याव अलङ्घिष्याम। तदनन्तरम् अग्रे अग्रिमः धातुः भवति त्रसि भाषार्थकेषु। अस्य रूपाणि वदामः। णिचिनुमि त्रंसि इति धातुः भवति, अतः लटि परस्मैपदपक्षे त्रंसयति त्रंसयतः त्रंसयन्ति त्रंसयसि त्रंसयत्थः त्रंसयथ त्रंसयामि त्रंसयावः त्रंसयामः। आत्मनेपदपक्षे त्रंसयते त्रंसयेते त्रंसयन्ते त्रंसयसे त्रंसयेथे त्रंसयध्वे त्रंसये त्रंसयावहे त्रंसयामहे। लिटि परस्मैपदपक्षे त्रंसयाञ्चकार त्रंसयाञ्चक्रतुः त्रंसयाञ्चक्रुः त्रंसयाञ्चकर्थ त्रंसयाञ्चक्रतुः त्रंसयाञ्चक्र त्रंसयाञ्चकार त्रंसयाञ्चकर त्रंसयाञ्चक्रुव त्रंसयाञ्चकृम। लिटि भुवि भुवि लिटि त्रंसयां बभूव त्रंसयां बभूवतुः त्रंसयां बभूवुः त्रंसयां बभूविथ त्रंसयां बभूवत्थुः त्रंसयां बभूव त्रंसयां बभूव त्रंसयां बभूविव त्रंसयां बभूविम। असिलिटि त्रंसयामास त्रंसयामासतुः त्रंसयामासुः त्रंसयामासिथ त्रंसयामासथुः त्रंसयामास त्रंसयामास त्रंसयामासिव त्रंसयामासिम। ततश्च आत्मनेपदपक्षे त्रंसयाञ्चक्रे त्रंसयाञ्चक्राते त्रंसयाञ्चक्रिरे त्रंसयाञ्चकृषे त्रंसयाञ्चक्राथे त्रंसयाञ्चकृध्वे त्रंसयाञ्चक्रे त्रंसयाञ्चकृवहे त्रंसयाञ्चकृमहे। लुटि परस्मैपदपक्षे त्रंसयिता त्रंसयितारौ त्रंसयितारः त्रंसयितासि त्रंसयितास्थः त्रंसयितास्थ त्रंसयितास्मि त्रंसयितास्वः त्रंसयितास्मः। आत्मनेपदपक्षे त्रंसयिता त्रंसयितारौ त्रंसयितारः त्रंसयितासे त्रंसयितासाथे त्रंसयिताध्वे त्रंसयिताहे त्रंसयितास्वहे त्रंसयितास्महे। लृटि परस्मैपदपक्षे त्रंसयिष्यति त्रंसयिष्यतः त्रंसयिष्यन्ति त्रंसयिष्यसि त्रंसयिष्यत्थः त्रंसयिष्यथ त्रंसयिष्यामि त्रंसयिष्यावः त्रंसयिष्यामः। आत्मनेपदपक्षे त्रंसयिष्यते त्रंसयिष्येते त्रंसयिष्यन्ते त्रंसयिष्यसे त्रंसयिष्येथे त्रंसयिष्यध्वे त्रंसयिष्ये त्रंसयिष्यावहे त्रंसयिष्यामहे। ततः लोटि परस्मैपदपक्षे त्रंसयतु त्रंसयतात् त्रंसयतां त्रंसयन्तु त्रंसय त्रंसयतात् त्रंसयतं त्रंसयत त्रंसयानि त्रंसयाव त्रंसयाम। आत्मनेपदपक्षे त्रंसयतां त्रंसयेतां त्रंसयन्तां त्रंसयस्व त्रंसयेतां त्रंसयध्वं त्रंसयै त्रंसयावहै त्रंसयामहै। लङि परस्मैपदपक्षे
अत्रंसयत् अत्रंसयताम् अत्रंसयन् अत्रंसयः अत्रंसयतम् अत्रंसयता अत्रंसयम् अत्रंसयाव अत्रंसयाम आत्मनेपदपक्षे अत्रंसयता अत्रंसयेताम् अत्रंसयन्त अत्रंसयथाः अत्रंसयेथाम् अत्रंसयध्वम् अत्रंसये अत्रंसयावहि अत्रंसयामहि विधिलिङ्गे परस्मैपदपक्षे त्रंसयेत् त्रंसयेतां त्रंसयेयुः त्रंसयेः त्रंसयेतं त्रंसयेत त्रंसयेयं त्रंसयेव त्रंसयेम आत्मनेपदपक्षे त्रंसयेत त्रंसयेयातां त्रंसयेरन् त्रंसयेथाः त्रंसयेयाथां त्रंसयेध्वं त्रंसयेय त्रंसयेवहि त्रंसयेमहि आशीर्लिङ्गे परस्मैपदपक्षे त्रंस्यात् त्रंस्यास्तां त्रंस्यासुः त्रंस्याः त्रंस्यास्तं त्रंस्यास्त त्रंस्यासं त्रंस्यास्व त्रंस्यास्म आत्मनेपदपक्षे त्रंसयीषीष्ट त्रंसयीषीयास्तां त्रंसयीषीरन् त्रंसयीषीष्ठाः त्रंसयीषीयास्थां त्रंसयीषीध्वं त्रंसयीषीय त्रंसयीषीवहि त्रंसयीषीमहि लुङि परस्मैपदपक्षे अतत्रंसत् अतत्रंसताम् अतत्रंसन् अतत्रंसः अतत्रंसतम् अतत्रंसत अतत्रंसम् अतत्रंसाव अतत्रंसाम आत्मनेपदपक्षे अतत्रंसत अतत्रंसेताम् अतत्रंसन्त अतत्रंसथाः अतत्रंसेथाम् अतत्रंसध्वम् अतत्रंसे अतत्रंसावहि अतत्रंसामहि ततः लृङि परस्मैपदपक्षे अत्रंसयिष्यत् अत्रंसयिष्यताम् अत्रंसयिष्यन् अत्रंसयिष्यः अत्रंसयिष्यतम् अत्रंसयिष्यत अत्रंसयिष्यम् अत्रंसयिष्याव अत्रंसयिष्याम आत्मनेपदपक्षे अत्रंसयिष्यत अत्रंसयिष्येताम् अत्रंसयिष्यन्त अत्रंसयिष्यथाः अत्रंसयिष्येथाम् अत्रंसयिष्यध्वम् अत्रंसयिष्ये अत्रंसयिष्यावहि अत्रंसयिष्यामहि इति णिच् पक्षे णिजभावपक्षे अपि वदामः यतोहि इदित् अस्ति धातुः त्रंसति त्रंसतः त्रंसन्ति त्रंससि त्रंसथः त्रंसथ त्रंसामि त्रंसावः त्रंसामः लिटि तत्रंस तत्रंसतुः तत्रंसुः तत्रंसिथ तत्रंसथुः तत्रंस तत्रंस तत्रंसिव तत्रंसिम लुटि त्रंसिता त्रंसितारौ त्रंसितारः त्रंसितासि त्रंसितास्थः त्रंसितास्थ त्रंसितास्मि त्रंसितास्वः त्रंसितास्मः लृटि त्रंसिष्यति त्रंसिष्यतः त्रंसिष्यन्ति त्रंसिष्यसि त्रंसिष्यत्थः त्रंसिष्यथ त्रंसिष्यामि त्रंसिष्यावः त्रंसिष्यामः ततः लोटि त्रंसतु त्रंसतात् त्रंसतां त्रंसन्तु त्रंस त्रंसतात् त्रंसतं त्रंसत त्रंसानि त्रंसाव त्रंसाम लङि अत्रंसत् अत्रंसताम् अत्रंसन् अत्रंसः अत्रंसतम् अत्रंसत अत्रंसम् अत्रंसाव अत्रंसाम विधिलिङि त्रंसेत् त्रंसेतां त्रंसेयुः त्रंसेः त्रंसेतं त्रंसेत त्रंसेयं त्रंसेव त्रंसेम आशीर्लिङि त्रंस्यात् त्रंस्यास्तां त्रंस्यासुः त्रंस्याः त्रंस्यास्तं त्रंस्यास्त त्रंस्यासं त्रंस्यास्व त्रंस्यास्म लुङि अत्रंसीत् अत्रंसीत् अत्रंसिष्टाम् अत्रंसिषुः अत्रंसीः अत्रंसिष्टम् अत्रंसिष्ट अत्रंसिषम् अत्रंसिष्व अत्रंसिष्म लृङि अत्रंसिष्यत् अत्रंसिष्यताम् अत्रंसिष्यन् अत्रंसिष्यः अत्रंसिष्यतम् अत्रंसिष्यत अत्रंसिष्यम् अत्रंसिष्याव अत्रंसिष्याम इति इमानि अत्र रूपाणि भवन्ति अग्रे धातुः अस्ति पिसि इति भाषार्थकः एव अत्र णिचिनुमि पिन्सि इति धातुः भवति लटि परस्मैपदपक्षे पिंसयति पिंसयतः पिंसयन्ति पिंसयसि पिंसयत्थः पिंसयथ पिंसयामि पिंसयावः पिंसयामः आत्मनेपदपक्षे पिंसयते पिंसयेते पिंसयन्ते पिंसयसे पिंसयेथे पिंसयध्वे पिंसये पिंसयावहे पिंसयामहे
लिटि परस्मैपदपक्षे पिंसयाञ्चकार पिंसयाञ्चक्रतुः पिंसयाञ्चक्रुः पिंसयाञ्चकर्थ पिंसयाञ्चक्रतुः पिंसयाञ्चक्र पिंसयाञ्चकार पिंसयाञ्चकृव पिंसयाञ्चक्रम। भुवि लिटि पिंसयां बभूव पिंसयां बभूवतुः पिंसयां बभूवुः पिंसयां बभूविथ पिंसयां बभूवथुः पिंसयां बभूव पिंसयां बभूव पिंसयां बभूविव पिंसयां बभूविव। असि लिटि पिंसयामास पिंसयामासतुः पिंसयामासुः पिंसयामासिथ पिंसयामासथुः पिंसयामास पिंसयामास पिंसयामासिव पिंसयामासिव। ततः आत्मनेपदपक्षे पिंसयाञ्चक्रे पिंसयाञ्चक्राते पिंसयाञ्चक्रिरे पिंसयाञ्चकृषे पिंसयाञ्चक्राते पिंसयाञ्चकृड्भे पिंसयाञ्चक्रे पिंसयाञ्चकृवहे पिंसयाञ्चकृमहे। लुटि परस्मैपदपक्षे पिंसयिता पिंसयितारो पिंसयितारः पिंसयितासि पिंसयितास्थः पिंसयितास्था पिंसयितास्मि पिंसयितास्वः पिंसयितास्मः। आत्मनेपदपक्षे पिंसयिता पिंसयितारो पिंसयितारः पिंसयितासे पिंसयितासाथे पिंसयिताद्भे पिंसयिताहे पिंसयितास्वहे पिंसयितास्महे। लृटि परस्मैपदपक्षे पिंसयिष्यति पिंसयिष्यतः पिंसयिष्यन्ति पिंसयिष्यसि पिंसयिष्यत्थः पिंसयिष्यथ पिंसयिष्यामि पिंसयिष्यावः पिंसयिष्यामः। आत्मनेपदपक्षे पिंसयिष्यते पिंसयिष्येते पिंसयिष्यन्ते पिंसयिष्यसे पिंसयिष्येथे पिंसयिष्यन्ध्वे पिंसयिष्ये पिंसयिष्यावहे पिंसयिष्यामहे। ततः लोटि परस्मैपदपक्षे पिंसयतु पिंसयतात् पिंसयतां पिंसयन्तु पिंसय पिंसयतात् पिंसयतं पिंसयत पिंसयामि पिंसयाव पिंसयाम। आत्मनेपदपक्षे पिंसयतां पिंसयेतां पिंसयन्तां पिंसयस्व पिंसयेथां पिंसयध्वं पिंसयै पिंसयावहै पिंसयामहै। लङि परस्मैपदपक्षे अपिंसयत् अपिंसयताम् अपिंसयन् अपिंसयः अपिंसयतम् अपिंसयत अपिंसयम् अपिंसयाव अपिंसयाम। आत्मनेपदपक्षे अपिंसयत अपिंसयेताम् अपिंसयन्त अपिंसयथाः अपिंसयेथाम् अपिंसयध्वम् अपिंसये अपिंसयावहि अपिंसयामहि। ततः विधिलिङि परस्मैपदपक्षे पिंसयेत् पिंसयेतां पिंसयेयुः पिंसयेः पिंसयेतं पिंसयेत पिंसयेयं पिंसयेव पिंसयेम। आत्मनेपदपक्षे पिंसयेत पिंसयेयातां पिंसयेरन् पिंसयेथाः पिंसयेयाथां पिंसयेध्वं पिंसयेय पिंसयेवहि पिंसयेमहि। आशीर्लिङि परस्मैपदपक्षे पिंस्यात् पिंस्यास्तां पिंस्यासुः पिंस्याः पिंस्यास्तं पिंस्यास्त पिंस्यासं पिंस्यास्व पिंस्यास्म। आत्मनेपदपक्षे पिंसयीषीष्ट पिंसयीषीयास्तां पिंसयीषीरन् पिंसयीषीष्ठाः पिंसयीषीयास्थां पिंसयीषीढ्वं पिंसयीषीय पिंसयीषीवहि पिंसयीषीमहि। लुङि परस्मैपदपक्षे अपिपिंसत् अपिपिंसताम् अपिपिंसन् अपिपिंसः अपिपिंसतम् अपिपिंसत अपिपिंसन् अपिपिंसाव अपिपिंसाम। आत्मनेपदपक्षे अपिपिंसत अपिपिंसेताम् अपिपिंसन्त अपिपिंसथाः अपिपिंसेथाम् अपिपिंसध्वम् अपिपिंसे अपिपिंसावहि अपिपिंसामहि। लृङि परस्मैपदपक्षे अपिंसयिष्यत् अपिंसयिष्यताम् अपिंसयिष्यन् अपिंसयिष्यः अपिंसयिष्यतम् अपिंसयिष्यत अपिंसयिष्यम् अपिंसयिष्याव अपिंसयिष्याम। आत्मनेपदपक्षे अपिंसयिष्यत अपिंसयिष्येताम् अपिंसयिष्यन्त अपिंसयिष्यथाः अपिंसयिष्येथाम् अपिंसयिष्यध्वम् अपिंसयिष्ये अपिंसयिष्यावहि अपिंसयिष्यामहि। ततः णिजभावपक्षे पिंसति पिंसतः पिंसन्ति पिंससि पिंसतः पिंसतः पिंसामि पिंसावः पिंसामः इति लटि लिटि पिपिंस पिपिंसतुः पिपिंसुः पिपिंसिथ पिपिंसथुः पिपिंस पिपिंस पिपिंसिव पिपिंसिम। लुटि पिंसिता पिंसितारौ पिंसितारः पिंसितासि पिंसितास्थः पिंसितास्थ पिंसितास्मि पिंसितास्वः पिंसितास्मः।
ततः लृटि पिंसिष्यति पिंसिष्यतः पिंसिष्यन्ति पिंसिष्यसि पिंसिष्यत्थः पिंसिष्यथः पिंसिष्यामि पिंसिष्यावः पिंसिष्यामः। लोटि पिंसतु पिंसतात् पिंसतां पिंसन्तु पिंस पिंसतात् पिंसतं पिंसत पिंसामि पिंसाव पिंसाम। लङि अपिंसत् अपिंसताम् अपिंसन् अपिंसः अपिंसतम् अपिंसत अपिंसन् अपिंसाव अपिंसाम। विधिलिङि पिंसेत् पिंसेतां पिंसेयुः पिंसेः पिंसेतं पिंसेत पिंसेयं पिंसेव पिंसेम। ततः आशीर्लिङि पिंस्यात् पिंस्यास्तां पिंस्यासुः पिंस्याः पिंस्यास्तं पिंस्यास्त पिंस्यासं पिंस्यास्व पिंस्यास्म। तदनन्तरं लुङि अपिंसीत् अपिंसिष्टाम् अपिंसीषुः अपिंसीः अपिंसिष्टम् अपिंसिष्टा अपिंसिषम् अपिंसिष्व अपिंसिष्म। लृङि अपिंसिष्यत् अपिंसिष्यताम् अपिंसिष्यन् अपिंसिष्यः अपिंसिष्यतम् अपिंसिष्यता अपिंसिष्यम् अपिंसिष्याव अपिंसिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति कुसि। अस्य णिचि नुमि कुंसि इति धातुः जायते। नुमः अनुस्वारः भवति सर्वत्र, तत्र भवन्तः अवधानं कुर्वन्तः स्युरेव इति चिन्तयामि। लटि परस्मैपदपक्षे कुंसयति कुंसयतः कुंसयन्ति कुंसयसि कुंसयत्थः कुंसयथः कुंसयामि कुंसयावः कुंसयामः। आत्मनेपदपक्षे कुंसयते कुंसयेते कुंसयन्ते कुंसयसे कुंसयेथे कुंसयध्वे कुंसये कुंसयावहे कुंसयामहे। लृटि परस्मैपदपक्षे कुंसयाञ्चकार कुंसयाञ्चकार कुंसयाञ्चक्रतुः कुंसयाञ्चक्रुः कुंसयाञ्चकर्थ कुंसयाञ्चक्रतुः कुंसयाञ्चक्र कुंसयाञ्चकार कुंसयाञ्चकर कुंसयाञ्चकृव कुंसयाञ्चकृम। भुवि पुंसयां बभूव पुंसयां बभूवतुः पुंसयां बभूवुः पुंसयां बभूविध पुंसयां बभूवथुः पुंसयां बभूव पुंसयां बभूव पुंसयां बभूविव पुंसयां बभूविम। ततः तत्र असिलिटि पुंसयामास पुंसयामासतुः पुंसयामासुः पुंसयामासिथ पुंसयामासतुः पुंसयामास पुंसयामास पुंसयामासिव पुंसयामासिम। लुटि परस्मैपदपक्षे कुंसयिता कुंसयितारो कुंसयितारः कुंसयितासि कुंसयितास्थः कुंसयितास्थ कुंसयितास्मि कुंसयितास्वः कुंसयितास्मः। आत्मनेपदपक्षे कुंसयिता कुंसयितारौ कुंसयितारः कुंसयितासे कुंसयितासाथे कुंसयिताध्वे कुंसयिताहे कुंसयितास्वहे कुंसयितास्महे। लृटि परस्मैपदपक्षे कुंसयिष्यति कुंसयिष्यतः कुंसयिष्यन्ति कुंसयिष्यसि कुंसयिष्यत्थः कुंसयिष्यथः कुंसयिष्यामि कुंसयिष्यावः कुंसयिष्यामः। आत्मनेपदपक्षे कुंसयिष्यते कुंसयिष्येते कुंसयिष्यन्ते कुंसयिष्यसे कुंसयिष्येथे कुंसयिष्यध्वे कुंसयिष्ये कुंसयिष्यावहे कुंसयिष्यामहे। लोटि परस्मैपदपक्षे कुंसयतु कुंसयतात् कुंसयतां कुंसयन्तु कुंसय कुंसयतात् कुंसयतं कुंसयत कुंसयामि कुंसयाव कुंसयाम। आत्मनेपदपक्षे कुंसयतां कुंसयेतां कुंसयन्तां कुंसयस्व कुंसयेथां कुंसयध्वं कुंसयै कुंसयावहै कुंसयामहै। लङि परस्मैपदपक्षे अकुंसयत् अकुंसयताम् अकुंसयन् अकुंसयः अकुंसयतम् अकुंसयत अकुंसयम् अकुंसयाव अकुंसयाम। आत्मनेपदपक्षे अकुंसयत अकुंसयेताम् अकुंसयन्त अकुंसयथाः अकुंसयेथाम् अकुंसयध्वम् अकुंसये अकुंसयावहि अकुंसयामहि। विधिलिङि परस्मैपदपक्षे कुंसयेत् कुंसयेतां कुंसयेयुः कुंसयेः कुंसयेतं कुंसयेत कुंसयेयं कुंसयेव कुंसयेम। आत्मनेपदपक्षे
कुंसयेता कुंसयेयातां कुंसयेरन् कुंसयेथाः कुंसयेयाथां कुंसयेध्वं कुंसयेय कुंसयेवहि कुंसयेमहि। आशीर्लिंगे परस्मैपदपक्षे कुंस्यात् कुंस्यास्तां कुंस्यासुः कुंस्याः कुंस्यास्तं कुंस्यास्ता कुंस्यासं कुंस्यास्व कुंस्यास्म। आत्मनेपदपक्षे कुंसयीषीष्ट कुंसयीषीयास्तां कुंसयीषीरन् कुंसयीषीष्ठाः कुंसयीषीयास्थां कुंसयीषीध्वं कुंसयीषीय कुंसयीषीवहि कुंसयीषीमहि। ततः अग्रे लुङि परस्मैपदपक्षः पक्षे अचुकुंसत् अचुकुंसताम् अचुकुंसन् अचुकुंसः अचुकुंसतम् अचुकुंसत अचुकुंसम् अचुकुंसाव अचुकुंसामः। आत्मनेपदपक्षे अचुकुंसता अचुकुंसेताम् अचुकुंसन्त अचुकुंसथाः अचुकुंसेथाम् अचुकुंसध्वम् अचुकुंसे अचुकुंसावहि अचुकुंसामहि। लृङि परस्मैपदपक्षे अकुंसयिष्यत् अकुंसयिष्यताम् अकुंसयिष्यन् अकुंसयिष्यः अकुंसयिष्यतम् अकुंसयिष्यत अकुंसयिष्यम् अकुंसयिष्याव अकुंसयिष्याम। आत्मनेपदपक्षे अकुंसयिष्यत अकुंसयिष्येताम् अकुंसयिष्यन्त अकुंसयिष्यथाः अकुंसयिष्येथाम् अकुंसयिष्यध्वम् अकुंसयिष्ये अकुंसयिष्यावहि अकुंसयिष्यामहि। ततः अग्रे धातुः भवति दशि इति। अस्य णिचि नैव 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 गतधातोः निजभावपक्षे अपि रूपाणि वक्तव्यानि खलु। अस्तु लटि कुंसति कुंसतः कुंसन्ति कुंससि कुंसथः कुंसथ कुंसामि कुंसावः कुंसामः। लिटि चुकुंस चुकुंसतुः चुकुंसुः चुकुंसिथ चुकुंसथुः चुकुंस चुकुंस चुकुंसिव चुकुंसिम। लुटि कुंसिता कुंसितारो कुंसितारः कुंसितासि कुंसितास्थः कुंसितास्थ कुंसितास्मि कुंसितास्वः कुंसितास्मः। लृटि कुंसिष्यति कुंसिष्यतः कुंसिष्यन्ति कुंसिष्यसि कुंसिष्यत्थः कुंसिष्यथः कुंसिष्यामि कुंसिष्यावः कुंसिष्यामः। लोटि कुंसतु कुंसतात् कुंसतां कुंसन्तु कुंसकुंसतात् कुंसतं कुंसत कुंसानि कुंसाव कुंसाम। लङि अकुंसत् अकुंसताम् अकुंसन् अकुंसः अकुंसतम् अकुंसत अकुंसम् अकुंसाव अकुंसाम। ततः विधिलिङि कुंसेत कुंसेतां कुंसेयुः कुंसेः कुंसेतं कुंसेत कुंसेयं कुंसेव कुंसेम। आशीर्लिङि कुंस्यात् कुंस्यास्तां कुंस्यासुः कुंस्याः कुंस्यास्तं कुंस्यास्ता कुंस्यासं कुंस्यास्व कुंस्यास्म। लुङि अकुंसीत् अकुंसिष्टाम् अकुंसिषुः अकुंसीः अकुंसिष्टम् अकुंसिष्ट अकुंसिषम् अकुंसिष्व अकुंसिष्म। लृङि अकुंसिष्यत् अकुंसिष्यताम् अकुंसिष्यन् अकुंसिष्यः अकुंसिष्यतम् अकुंसिष्यत अकुंसिष्यम् अकुंसिष्याव अकुंसिष्याम। इति कुसि इति धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते दशि। अस्य रूपाणि वदामः। तत्र णिचि नुमि दञ्झि इति धातुः जायते। तस्य लटि परस्मैपदपक्षे दंशयति दंशयतः दंशयन्ति दंशयसि दंशयत्थः दंशयथ दंशयामि दंशयावः दंशयामः। आत्मनेपदपक्षे दंशयते दंशयेते दंशयन्ते दंशयसे दंशयेथे दंशयध्वे दंशये दंशयावहे दंशयामहे इति रूपाणि भवन्ति। लिटि परस्मैपदपक्षे दंशयाञ्चकार दंशयाञ्चक्रतुः दंशयाञ्चक्रुः दंशयाञ्चकर्थ दंशयाञ्चक्रतुः दंशयाञ्चक्र दंशयाञ्चक्रतुः दंशयाञ्चक्र। सम्यक् उत्तमपुरुषे दंशयाञ्चकार दंशयाञ्चकर दंशयाञ्चक्रुव दंशयाञ्चक्रुम। भुवि लिटि दंशयां बभूव दंशयां बभूवतुः दंशयां बभूवुः दंशयां बभूविथ दंशयां बभूवथुः दंशयां बभूव दंशयां बभूव दंशयां बभूविव दंशयां बभूविम। असि लिटि दंशयामास दंशयामासतुः दंशयामासुः दंशयामासिथ दंशयामासत्थुः दंशयामास दंशयामास दंशयामासिव दंशयामासिम। आत्मनेपदपक्षे दंशयाञ्चक्रे दंशयाञ्चक्राते दंशयाञ्चक्रिरे
दंशयाञ्चकृषे दंशयाञ्चक्राथे दंशयाञ्चकृष्वे दंशयाञ्चक्रे दंशयाञ्चकृभे दंशयाञ्चकृमहे। लुटि परस्मैपदपक्षे दंशयिता दंशयितारौ दंशयितारः दंशयितासि दंशयितास्थः दंशयितास्थ दंशयितास्मि दंशयितास्वः दंशयितास्मः। आत्मनेपदपक्षे दंशयिता दंशयितारौ दंशयितारः दंशयितासे दंशयितासाथे दंशयिताद्वे दंशयिताहे दंशयितास्वहे दंशयितास्महे। लृटि परस्मैपदपक्षे दंशयिष्यति दंशयिष्यतः दंशयिष्यन्ति दंशयिष्यसि दंशयिष्यथः दंशयिष्यथ दंशयिष्यामि दंशयिष्यावः दंशयिष्यामः। आत्मनेपदपक्षे दंशयिष्यते दंशयिष्येते दंशयिष्यन्ते दंशयिष्यसे दंशयिष्येथे दंशयिष्यद्वे दंशयिष्ये दंशयिष्यावहे दंशयिष्यामहे। लोटि परस्मैपदपक्षे दंशयतु दंशयतात् दंशयतां दंशयन्तु दंशय दंशयतात् दंशयतं दंशयत दंशयानि दंशयाव दंशयाम। आत्मनेपदपक्षे दंशयतां दंशयेतां दंशयन्तां दंशयस्व दंशयेथां दंशयध्वं दंशयै दंशयावहै दंशयामहै। लङि परस्मैपदपक्षे अदंशयत् अदंशयताम् अदंशयन् अदंशयः अदंशयतम् अदंशयत अदंशयम् अदंशयाव अदंशयाम। आत्मनेपदपक्षे अदंशयत अदंशयेताम् अदंशयन्त अदंशयथाः अदंशयेथाम् अदंशयध्वम् अदंशये अदंशयावहि अदंशयामहि। विधिलिङ्गि परस्मैपदपक्षे दंशयेत् दंशयेतां दंशयेयुः दंशयेः दंशयेतं दंशयेत दंशयेयं दंशयेव दंशयेम। आत्मनेपदपक्षे दंशयेत दंशयेयातां दंशयेरन् दंशयेथाः दंशयेयाथां दंशयेध्वं दंशयेय दंशयेवहि दंशयेमहि। आशीलिङ्गि परस्मैपदपक्षे दंश्यात् दंश्यास्तां दंश्यासुः दंश्याः दंश्यास्तं दंश्यास्त दंश्यासं दंश्यास्व दंश्यास्म। आत्मनेपदपक्षे दंशयिषीष्ट दंशयिषीयास्तां दंशयिषीरन् दंशयिषीष्ठाः दंशयिषीयास्थां दंशयिषीढ्वं दंशयिषीय दंशयिषीवहि दंशयिषीमहि। लुङि परस्मैपदपक्षे अददंशत् अददंशताम् अददंशन् अददंशः अददंशतम् अददंशत अददंशम् अददंशाव अददंशाम। आत्मनेपदपक्षे अददंशत अददंशेताम् अददंशन्त अददंशथाः अददंशेथाम् अददंशध्वम् अददंशे अददंशावहि अददंशामहि। लृङि परस्मैपदपक्षे अदंशयिष्यत् अदंशयिष्यताम् अदंशयिष्यन् अदंशयिष्यः अदंशयिष्यतम् अदंशयिष्यत अदंशयिष्यम् अदंशयिष्याव अदंशयिष्याम। आत्मनेपदपक्षे अदंशयिष्यत अदंशयिष्येताम् अदंशयिष्यन्त अदंशयिष्यथाः अदंशयिष्येथाम् अदंशयिष्यध्वम् अदंशयिष्ये अदंशयिष्यावहे अदंशयिष्यामहे। णिजभावपक्षे लटि दंशति दंशतः दंशन्ति दंशसि दंशतः दंशथ दंशामि दंशावः दंशामः। लिटि ददंश ददंशतुः ददंशुः ददंशिथ ददंशथुः ददंश ददंश ददंशिव ददंशिम। लुटि दंशिता दंशितारौ दंशितारः दंशितासि दंशितास्थः दंशितास्थ दंशितास्मि दंशितास्वः दंशितास्मः। लृटि दंशिष्यति दंशिष्यतः दंशिष्यन्ति दंशिष्यसि दंशिष्यथः दंशिष्यथ दंशिष्यामि दंशिष्यावः दंशिष्यामः। लोटि दंशतु दंशतात दंशतां दंशन्तु दंशतात दंशतं दंशत दंशानि दंशाव दंशाम। लङि अदंशत् अदंशताम् अदंशन् अदंशः अदंशतम् अदंशत अदंशम् अदंशाव अदंशाम। विधिलिङि दंशेत् दंशेतां दंशेयुः दंशेः दंशेतं दंशेत दंशेयं दंशेव दंशेम। आशीलिङि दंश्यात् दंश्यास्तां दंश्यासुः दंश्याः दंश्यास्तं दंश्यास्त दंश्यासं दंश्यास्व दंश्यास्म। लुङि अदंशीत् अदंशिष्टाम् अदंशिषुः अदंशीः अदंशिष्टम् अदंशिष्ट अदंशिषम् अदंशिष्व अदंशिष्म। लृङि अदंशिष्यत् अदंशिष्यताम् अदंशिष्यन् अदंशिष्यः अदंशिष्यतम् अदंशिष्यत अदंशिष्यम् अदंशिष्याव अदंशिष्याम। इति दशि इति धातोः रूपाणि भवन्ति। अद्यतनपाठे अत्रैव उपसंहर्तिं कुर्मः।
अग्रिमान् धातून् अग्रिमे पाठे पठिष्यामः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 9विंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।